श्रीमात्रे नमः श्रीवाराही अष्टोत्तरशतनामावळि ॐ वराहवदनायै नमः ॐ वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रोडाननायै नमः ॐ कोलमुख्यै नमः ॐ जगदम्बायै नमः ॐ तारुण्यै नमः ॐ विश्वेश्वर्यै नमः ॐ सिंहिन्यै नमः ॐ चक्रिण्यै नमः ॐ खड्गशूलगदाहस्तायै नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्तायै नमः ॐ भक्तानाम् अभयप्रदायै नमः ॐ इष्टार्धदायिन्यै नमः ॐ घोरायै नमः ॐ महाघोरायै नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अन्धे अन्धिन्यै नमः ॐ ॐन्धे रुन्धिन्यै नमः ॐ जम्भे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ఓ దేస్్యై నమ శత్రునాశిన్య నమ్మ ఓం అష్టభుజాయై అష్టభుజాయ ఓం చతుర్హస్తాయై ఉన్మత్తభైరవాస్థాయి ఓం ఉన్మత్త కపిలలోచనాయ నో పంచం యై నమ్మ ఓం లోకేస్య నమ్ ఓం నీలమణిప్రభాయై నమ ॐ अञ्जनाद्रिप्रतीकासाय नमः ॐ सिंहारूढायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नीलायै नमः ॐ इन्दीवरसन्निभायै नमः ॐ घनस्तनसमोपेताय नमः कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवनासिन्यै नमः ॐ सगुणाय नमः ॐ निष्कलायै नमः ॐ विद्याय नमः ॐ नित्या विश्ववशङ्कर्यै नमः ॐ महारूपायै नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रितायै नमः ॐ विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनामभयङ्कर्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाङ्गायै नमः ॐ परमेश्वरवल्लभायै नमः ॐ सुधायै नमः ॐ स्तुत्यै नमः ॐ सुरे नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ अभयप्रदायै नमः ॐ हदेहसम्भूतायै नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्यायै नमः ॐ सुभदायै अशुभवारिण्यै नमः ॐ शत्रूं वाक्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मतिस्तम्भनकारिण्ये नमः ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्ये नमः ॐ शत्रूणां मुखस्तम्भन्यै नमः ॐ शत्रूणां जिह्वास्तम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयङ्कर्यै नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ भैरवीप्रियायै नमः ॐ मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्यै नमः ॐ चिन्तितार्थप्रदायिन्यै नमः ॐ भक्ता भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ॐ सर्वमयायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषनासिनायै नमः ॐ बृहद्वारायै नमः इति श्रीवाराही अष्टोत्तरशतनामावलिसम्पूर्णम्